Harihi Om Shri Gurubhyo Namaha. This Narayaniyam is recorded by separating each stanza word by word for easy learning and familiarizing. Please share your feedback in the comments. Kindly subscribe and share to others. Om Namo Bhagavate Vasudevaya. Om Namo Narayanaya. श्रीमन्नारायणीयम् दशकम् 46 श्लोक 6 अपि मृल्लव अपि मृल्लव अपि मृल्लव दर्शन उत्सुकाम् दर्शन उत्सुकाम् दर्शनोत्सुकाम् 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 अपि मृल्लव दर्शनोत्सुकाम् अपि मृल्लव दर्शनोत्सुकाम् अपि मृल्लव दर्शनोत्सुकाम् जननीं ताम् बहु तर्पयन् इव बहु तर्पयन् इव बहु तर्पयन्निव बहु तर्पयन्निव बहु तर्पयन्निव जननीं ताम् बहु तर्पयन्निव जननीं ताम् बहु तर्पयन्निव जननीं ताम् बहु तर्पयन्निव अपि मृल्लवदर्शनोत्सुकाम् जननीं ताम् बहु तर्पयन्निव अपि मृल्लवदर्शनोत्सुकाम् जननीं ताम् बहु तर्पयन्निव अपि मृल्लवदर्शनोत्सुकाम् जननीं ताम् बहु तर्पयन्निव पृथिवीं निखिलाम् पृथिवीं निखिलाम् पृथिवीं निखिलाम् न केवलम् न केवलम् न केवलम् पृथिवीं निखिलाम् न केवलम् पृथिवीं निखिलाम् न केवलम् पृथिवीं निखिलाम् न केवलम् भुवनान् अपि भुवनान् अपि भुवनानपि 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 अखिलान् अदीदृशः अखिलान् अदीदृशः अखिलान् यदीदृशः अखिलान् यदीदृशः अखिलान् यदीदृशः भुवनान्यपि अखिलान् अदीदृशः भुवनान्यपि अखिलान् यदीदृशः भुवनान्यप्यखिलान् यदीदृशः भुवनान्यप्यखिलान् यदीदृशः भुवनान्यप्यखिलान् यदीदृशः पृथिवीं निखिलाम् न केवलम् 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 भुवनान्यप्यखिलान् यदीदृशः अतिमृल्लवदर्शनोत्सुकाम् जननीं ताम् बहु तर्पयन्निव पृथिवीं निखिलाम् न केवलम् भुवनान्यप्यखिलान् यदीदृशः अपि मृल्लवदर्शनोत्सुकाम् जननीं ताम् बहु तर्पयन्निव पृथिवीं निखिलाम् न केवलम् भुवनान्यप्यखिलान् यदीदृशः अपि मृल्लवदर्शनोत्सुकाम् जननीं ताम् बहु तर्पयन्निव पृथिवीं निखिलाम् न केवलम् भुवनान्यप्यखिलान् यदीदृशः अपि मृल्लवदर्शनोत्सुकाम् जननीं ताम् बहु तर्पयन्निव पृथिवीं निखिलाम् न केवलम् भुवनान्यप्यखिलान् यदीदृशः अपि मृल्लवदर्शनोत्सुकाम् जननीं ताम् बहु तर्पयन्निव पृथिवीं निखिलाम् न केवलम्
भुवनान्यप्यखिलान्यदीदृशः अपि मृल्लवदर्शनोत्सुकाम् जननीं ताम् बहुतर्पयन्निव पृथिवीम् निखिलाम् न केवलम् भुवनान्यप्यखिलान्यदीदृशः